अथ श्रीदेवी भुजङ्गस्तोत्रम्। श्रीः विरिञ्चादिभिः पञ्चभिर्लोकपालैः समूढे महानन्दपीठे निषण्णम् धनुर्बाणपाशाङ्कुशप्रोतहस्तं महास्त्रैपुरं शङ्कराद्वैतमव्यात् यदन्नादिभिः पञ्चभिः कोशजालैः शिरःपक्षपुश्चात्मकैरन्तरन्तः निगूढे महायोगपीठे निषण्णं पुरारेरतान्तःपुरं नौमि नित्यम् विरिञ्चादिरूपैः प्रपञ्चे विहृत्य स्वतन्त्रा यदा स्वात्म विश्रान्तिरेषा तदा मानमातृप्रमेयातिरिक्तं परानन्दमीढे भवानी त्वदीयम् विनोदाय चैतन्यमेकं विभज्य द्विधा देवि जीव शिवश्चेति नाम्ना शिवस्यापि जीवत्वमापादयन्ति पुनर्जीवमेनं शिवं वा करोषि समाकुञ्चमूलं हृदिन्यस्य वायुं मनोभ्रूबिलं प्रापयित्वा निरुत्ताः ततः सच्चिदानन्दरूपे पदे ते भवत्यम्ब जीवः शिवस्त्वेन केचित् शरीरेति कष्टे रिपो पुत्रवर्गे सदा भीतिमूले कलत्रे धने वा न कश्चिद्विरज्यत्यहो देवि चित्रं कथं त्वत्कटाक्षं विना तत्त्वबोधः शरीरे धने पत्यवर्गे कलत्रे विरक्तस्य सद्देशिकादिस्तबुद्धेः यदाकस्मिकं ज्योतिरानन्दरूपं समाधौ भवेत् तत्त्वमम्बस्य सत्यम् मृषान्यो मृषान्यः परो मिश्रमेनं परः प्राकृतं चापरो बुद्धिमात्रम् प्रपञ्चं मिमीते मुनीनां गणोऽयं तदेतत्त्वमेवेति न त्वां जहीमः निरुद्धि प्रतिष्ठा च विद्या च शान्ति तथा शान्त्यतीतेति पञ्चीकृताभिः कलाभिः परे पञ्चविंशात्मिकाभिः स्वमेकैव सेव्या शिवा भिन्नरूपा अगाधेऽत्र संसारपङ्के निमग्नं कलत्रादिभारेण खिन्नं नितान्तम् महामोहपाशौगबद्धं चिरान्मां समुद्धर्तुमम्ब त्वमेकैव शक्ता समारभ्य मूलं घतो ब्रह्मचक्रं भवद्दिव्य चक्रेश्वरी धाम भाजः महासिद्धिसङ्गात कल्पद्रुमाभानवाप्याम्ब नादानुपस्थे च योगी गणेशैर्ग्रहैरम्ब नक्षत्रपङ्क्त्या तथा योगिनी राशिपीठैरभिन्नम् महाकालमात्मानमामृष्य लोकं विदसे कृतिं वा स्थितिं वा महेशी
लसत्तारहारमतिस्वश्च चेलां वहन्तीं करे पुस्तकं चाक्षमालाम् शरश्चन्द्रकोटिप्रभाभासुरात्वं सकृद्भावयन् भारती वल्लभ स्यात् समुद्यसहस्रार्कबिम्बाभवक्त्रं स्वभासैव सिन्दूरिता जाण्डकोटिम् धनुर्बाणपाशाङ्कुशान् धारयन्तीं स्मरन्तः स्मरं वापि सम्मोहयेयुः मणिस्योतताटङ्कशोणास्य बिम्बं हरित्पट्टवस्त्रं त्वगुल्लासिभूषाम् हृदभावयं स्तप्तहेमप्रभां त्वां श्रियो नाशयत्यम्ब चाञ्चल्यभावम् महामन्त्रराजान्तबीजं पराख्यं स्वतोऽन्यस्तबिन्दु स्वयं न्यस्तहार्धम् भवद्वक्त्रवक्षोज गुह्याभिधानं स्वरूपं सकृद्भावये सत्वमेव तथान्ये विकल्पेषु निर्वर्णचित्तास्तदेकं समाधाय बिन्दुत्रयन्ते परानन्दसन्धानसिन्धौ निमग्नाः पुनर्गर्भरन्ध्रं न पश्यन्ति धीराः त्वदुन्मेषलीलानुबन्धाधिकार विरिञ्चादिकान् स्वद्गुणाम्भोधिबिन्दून् भजन्तस्तितीर्षन्ति संसारसिन्धुं शिवे तावकेन सुसंभावनेयम् कदा वा भवत्पादपोतेन तूर्णं भवाम्भोधिमुत्तीर्य पूर्णान्तरङ्गः निमज्जन्तमेनं दुराशाविशाब्दौ समालोक्य लोकं कथं पर्युदासे कदा वा ऋषिकाणि साम्यं भजेयुः कदा वा न शत्रुर्न मित्रं भवानि कदा वा दुराशा विशूषीज्विलोपः कदा वा मनो मे समूलं विनश्येत् नमो वाकमाशास्महे देवि युष्म त्वदाम्बोजयुग्माय तिग्माय गौरी विरिञ्चादिभास्वत्किरीटप्रतोली प्रदीपायमान प्रभाभास्वराय कचे चन्द्ररेखं कुचे तारहारं करे स्वादुचापं शरे षट्पदौघम् स्मरामि स्मरारेरभिप्रायमेकं मदागूर्णनेत्रं मदीयं निधानम् शरेष्वेव नासा धनुष्वेव जिह्वा जपापाटले लोचने ते स्वरूपे त्वगेशा भवश्चन्द्रकण्डे श्रवो मे गुणे ते मनोवृत्तिरम्ब त्वयि स्यात् जगत्कर्मधीरान् वचोदूतकीरान् कुचन्यस्तहारान् कृपासिन्धुपूरान् भवाम्भोधिपारान् महापापदूरान् भजे वेदसारान् शिवप्रेमदारान् सुधासिन्धुसारे चिदानन्दनीरे समुत्फुल्लनीपे सुरत्नान्तरीपे मणिव्यूहसाले स्थिते हैमशाले मनोजारिवामे निषण्णं मनो मे दृगन्ते विलोला सुगन्धेषु माला
प्रपञ्चेन्द्रजाल विपस्सिन्धुकूल मुनिस्वान्तशाला नमल्लोकपाल हृदि प्रेमलोलामृतस्वादुलीला जगज्जालमेतत्त्वयैवाम्ब सृष्टं त्वमेवाद्ययासीन्द्रियैरर्थजालम् त्वमेकैव कर्त्री त्वमेकैव भोक्त्री न मे पुण्यपापे न मे बन्धमोक्षौ इति प्रेमभारेण किञ्चिन्मयोक्तं न बुद्धैव तत्त्वं मदीयं त्वदीयम् विनोदाय बालस्य मौर्ख्यं हि माता स्तदेतत्प्रलापस्तुतिं मे गृहाण इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतो देवीभुजङ्गस्तोत्रं सम्पूर्णम्।